श्रूयते वा? मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। वेदेशं प्रति श्रूयते वा? कृष्णं प्रति श्रूयते। इदानीं स्वादिसन्धिप्रकरणम् आरम्भणीयं खलु? सत्यं। तत्र स्वादिसन्धिः पञ्चसन्धिमध्ये अन्तिमः सन्धिः वर्तते। अत्र अहम् एवं मन्ये षोडशसूत्राणि अत्र नैव वार्तिकद्वयम् एवं षोडशसूत्राणि अत्र प्रकरणे व्याख्यातानि अर्थात् पाठितानि इति मन्ये। यद्यपि अयं सन्धिः हल् सन्धिः एव, हल् सन्धिमध्ये पठितुं शक्यते स्म, तथापि अध्येतॄणां स्वाधिस्थानिककार्यसन्धेः सति इदं प्रकरणम् अवलोक्य झटिति निर्णयं कर्तुं शक्यते। अतः इदं पृथक् प्रकरणं कल्पितं वर्तते। यथा अत्सन्धौ एव प्रकृतिभावः प्रकरणमपि अन्तर्भवति, तथापि तस्य प्राधान्यतया वक्तुं पृथक्करणं कृतं वर्तते। तद्वदत्रापि अत्र प्रथमं सूत्रं वर्तते। अत्र स्वाधिसन्धि इति किमर्थम् उच्यते इत्युक्ते सु आदि सु इत्यादि सु औजस् औट् अम् औक्षस् इत्यादि प्रत्ययाः विधीयते अग्रे वक्ष्यमाणसूत्रेण। अतः तस्य कृते अर्थात् सु इत्यादि प्रत्ययानां कृते किं कार्यं भवति इति जिज्ञासायाम् इदं प्रकरणम् आरब्धम्। अत एव सु आदिसन्धि स्वादिसन्धिः इति कथ्यते। एवम् अत्र प्रथमं सूत्रं वर्तते। वक्ष्यमाणसूत्रम् अत्र ज्ञापयति, यद्यपि शब्दप्रकरणे एव तत्सूत्रम् आगच्छति अजन्तपुल्लिङ्गप्रकरणे स्वौजसमौच्चष्टाभ्यां बिस् इत्यादि सूत्रं, तत्र सु औजस् इत्यादि प्रत्ययाः विहिताः वर्तन्ते। तथा च तेन शिव इति शब्दः वर्तते इति मन्यताम्। शिव इति शब्दस्य सुप्रत्ययः भवति। तथा च किं भवति तदा? शिव सु इत्यत्र उकारः अनुबन्धेन लोपः भवति। तथा च शिव स इत्यवस्थायां शिव स इत्यस्ति, तत्र अर्च्यः इति पदमपि योज्यं। तथा च शिव स अर्च्यः इत्यवस्थायाम् अत्र कथयति इदानीं सूत्रं ससजुषो रुः इति। ऋत्वविधायकं द्विपदात्मकम् इदं सूत्रं वर्तते। अत्र ससजुषोः रुः इति पदच्छेदः, यद्यपि ससजुषो रुः इत्यस्ति, तथापि तत्र ससजुषोः इत्यत्र ससजुषोर् इत्यस्ति। रेफस्य रोरि इति सूत्रेण लोपः भवति, अनन्तरं ससजुषो रुः इति भवति। परन्तु पदच्छेदकाले ससजुषोः रुः इति तत्र पदच्छेदः कर्तव्यः भवति। तत्र ससजुषोः इत्यस्य विग्रहवाक्यम् एवं भवति: सश्च सजूश्च सश्च सजूश्च ससजुषौ तयोः ससजुषोः इति। तत्र सा इत्यत्र अकारः उच्चारणार्थः, सश्च इत्यत्र अकारः उच्चारणार्थः, तस्य प्रत्ययमध्ये अपि तस्य स्वीकारः न कर्तव्यः, अर्थात् अकारविशिष्टसकारः इति न मन्तव्यः। तथा च अत्र पदस्य इति अधिकारसूत्रं वर्तते, अधिकारसूत्रं। तथा च अत्र किं भवति इत्युक्ते ससजुषौ तस्यैव अर्थात् पदस्यैव ससजुषौ विशेषणे भवतः,
तथा च विशेषणं भवति चेत् तदा किं भवति येन विधिस्तदन्तस्य इति परिभाषया तदन्तविधिः भवति। तदन्तविधिः भवति चेत् एवञ्च सूत्रार्थः एवं सम्पद्यते सकारान्तं सजुःशब्दान्तञ्च यत् तस्य रुः स्यात् इति। सकारान्तं यत् पदं तस्य एवं सजुःशब्दान्तं च यत् तस्य रुः स्यात् इति। तत्र रुः स्यात् इत्युक्ते पदान् तत्र सकारान्तं यत् पदम् इत्युक्ते पदस्य न भवति अपि तु अलोन्त्यस्य इति परिभाषया अन्त्यस्य भवति, अन्त्यस्य। तथा च पदान्ते विद्यमानसकारस्य एवं सजूष शब्दे विद्यमान अन्तिमवर्णस्य तथा च तत्र रुत्वं भवति इति। तदेव अत्र कौमुद्यां फलितार्थकथनं वर्तते। तत्र फलितार्थकथनम् अर्थात् पदान्तस्य सस्य सजुःशब्दस्य च रुः स्यात् इति। एवञ्च रुः स्यात् तत्र ऋकारः रुत्वं भवति इत्यभिप्रायः। तत्र रुः इत्यत्र यद्यपि उकार अनुबन्धः यद्यपि तत्र उच्चारणम् उकारविशिष्टरेफस्य उच्चारणं भवति तथा च तत्र उकारः लुप्तः भवति, अनुबन्धेन लोपः भवति। तथा च तत्र ऋ इत्येव तिष्ठति, ऋ इति रेफ एव तिष्ठति। तत्र किमर्थं ऋकारस्य अनुबन्धेन लोपः कृतः इति तु अग्रे तत्र स्फुटी भविष्यति, तथापि किञ्चिदिव वदामि तत्र तद्विषये। अत्र यद्यपि शिवर् अर्च्यः इति भवति, इदानीं ससजुषोरुः इति सूत्रेण ऋत्वं भवति चेत् शिवर् अर्च्यः इति भवति। शिवर् अर्च्यः इत्यवस्थायाम् अत्र अग्रिम वक्ष्यमाणसूत्रेण अतोरोरप्लुतादप्लुते इति सूत्रेण अतः परस्य रोः उः स्यादित्युक्तत्वात् ऋत्वस्य उकारः विधीयते, उकारः। तथा च शिवर् इत्यत्र शिव उ इति भवति, शिव उ अर्च्यः इति। एवञ्च तत्र उत्वं भवति, परन्तु केवल सहजरेपः कुत्र भवति, सहजरेपः कुत्र भवति तत्र उत्वं न भवति। कुत्र इति चेत् इदानीं प्रातर् अर्च्यः इति स्वीकुर्मः। प्रातर् अर्च्यः, प्रातर् अर्च्यः इत्यवस्थायाम् अत्र प्रातर् इत्यत्र सहजः रेपः सः, न तु उकारविशिष्टरेपः। अतः तत्र तावत् उत्वं न इष्यते अस्माभिः, अतः तत्र उत्वं न भवति। तथा च यत्र उत्वं भवति इत्युक्ते यत्र उकार अनुबन्धविशिष्टः रेपः भवति तत्रैव उत्वं भवति। अत एव अत्र उकारस्य अनुबन्धः कृतः वर्तते उत्वविधानार्थं। परन्तु केवल सहजरेपः कुत्र भवति तत्र तु उत्वं न भवति इत्यभिप्रायः। एवम् अवगतमिति मन्ये। अनुबन्ध इत्युक्ते लोपः भविष्यति इति। अनुबन्ध इत्युक्ते आम् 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 इत्संज्ञाविधानेन यस्य तस्य लोपः इति लोपः भवति तस्यैव वैयाकरणाः अनुबन्धः इति नामान्तरेण व्यवहरन्ति। एवम् अवगतम्? अनन्तरं सूत्रं वर्तते अतोरोरप्लुतादप्लुते इति। यद्यपि इदं सूत्रं किं भवति, शिवस् अर्च्यः इत्यस्ति। शिवस् अर्च्यः इत्यवस्थायां यद्यपि तत्र जलां जशोन्ते इति सूत्रेण तत्र जष्ट्वं स्यात्, जष्ट्वं जल्वर्णानाम् अन्त्ये विद्यमान जल्वर्णानाम्, अर्थात् जल् नाम शशसर् हल्, तत्र शशसर् इत्यत्र सकारः अपि किं भवति, जल्वर्णः भवति। तथा च तस्य जलां जशोन्ते अन्ते किं भवति, जश्वर्णः भवति इत्युक्ते ऋतुलसानां दन्ताः इत्युक्तत्वात् तत्र अल्पप्राणदकारस्य आदेशः भवति। एवञ्च तत्र एवं जष्ट्वे प्राप्ते
तस्य अपवादतया इदं सूत्रम् उक्तं वर्तते ससजुषोरुः इति। अतः तत्र किं न तत्र यद्यपि जष्ट्वे प्राप्ते तं प्रबाद्य अत्र अनेन सूत्रेण ऋत्वं भवति इत्यभिप्रायः। अत एव कौमुदीकारः तथैव लिखति तत्र जष्ट्वापवादः इति। ससजुषोरुः इति सूत्रं जष्ट्वापवादः अर्थात् जलं जशोन्ते इति सूत्रस्य अपवादः इत्यभिप्रायः। एवम् अतोरोरप्लुतादप्लुते इदानीं शिवर् अर्च्यः इत्यस्ति। एतादृश अवस्थायां किं भवति इति चेत् तत्र वक्ति अतोरोरप्लुतादप्लुते इति। अतः रोः अप्लुतात् अप्लुते इति चतुष्पदात्मकं सूत्रं वर्तते। अत्र रोः स्थाने उत्वविधायकं वर्तते इदं सूत्रम्, ऋत्वस्थाने उत्वविधायकं वर्तते इदं सूत्रम्। अतः इति पञ्चम्यन्तं न तु तत्र तपरकरणं कृतं। तथा च अतः इति पञ्चम्यन्तं, रोः इति षष्ट्यन्तं पदम्, एवमेव अप्लुतात् इति पञ्चम्यन्तं पदम्, अप्लुते इति सप्तम्यन्तं पदम् इत्थञ्च चत्वारि पदानि सूत्रे अस्मिन् सन्ति। अत्र येङपदान्तादति इति सूत्रात् अति इत्यनुवर्तते। अनन्तरं ऋत उत् इति सूत्रेण अत्र उत् इत्यनुवर्तते। तथा च सर्वम् आहत्य एवं सूत्रार्थः सम्पद्यते अप्लुतात् अतः परस्य। अत्र अतः इति तपरकरणम् इत्येव स्वीकुर्वन्तु। अप्लुतात् अतः परस्य रोः उः स्यात् अप्लुते अति इति। तथा च अत्र इदानीं शिवर् अर्च्यः इत्यवस्थायां शिवर् इत्यत्र सुप्रत्यये कृते अनुबन्धलोपे तत्र सुप्रत्ययस्य ऋत्वे कृते च शिवरु अर्च्यः इत्यस्ति। अत्र वकारोत्तरवर्तिनः ह्रस्व अकारात् परः रुः वर्तते। तथा च रोः परश्च ह्रस्व अकारः, अर्च्यः इत्यत्र ह्रस्व अकारः वर्तते। अतः रोः स्थाने उत्वे कृते उत्वं भवति चेत् तदा किं भवति, शिव उ अर्च्यः इति भवति। शिव उ अर्च्यः इत्यवस्थायां तत्र एवं तत्र वदति किमिति, तत्र भो भगो अगो अपूर्वस्य इति यत्त्वस्य अपवादः इति। यद्यपि तत्र शिव ऋ अर्च्यः इत्यवस्थायां भो भगो अगो अपूर्वस्य योषि इति सूत्रेण यत्त्वं प्राप्तं। तत्कथमिति अग्रे तत्सूत्रम् आगच्छति, तत्रैव भवतां स्वयमेव ज्ञातुं शक्नुवन्ति। अतः तस्य इदानीं व्याख्यानं न करोमि। तथा च तत्र यत्त्वं प्राप्तम् इत्येव मन्यतां। तथा च किं भवति, तत्र यत्त्वे प्राप्ते अनेन उत्वं विधीयते। अतः किं भवति, अत्र भो भगो अगो अपूर्वस्य इत्यस्य अपवादः भवति इदं सूत्रम्, अपवादसूत्रं। तथा च अपवादत्वात् अत्र किम् एवम् अनेन सूत्रेण उत्वमेव भवति न तु यत्त्वं भवति इत्यभिप्रायः। तत्र यद्यपि उत्वं भवति इत्युक्तवन्तः, परन्तु उत्वमपि कथं भवति, कुतः इत्युक्ते ससजुषोरुः इति सूत्रेण यत् ऋत्वं कृतं वर्तते तत् अस्य सूत्रस्य ज्ञानमेव नास्ति। कुतः इत्युक्ते ससजुषोरुः इति सूत्रं तावत् कुत्र वर्तते, अष्टाध्याय्याम् अष्टमाध्याये द्वितीयपादे वर्तते ससजुषोरुः इति सूत्रम्। अतोरोरप्लुतादप्लुते इति सूत्रं तावत् षष्ठाध्याये आदिम अध्याये विद्यते, प्रथमाध्याये विद्यते इदं सूत्रं। तथा च सपादसप्ताध्यायीं प्रति त्रिपाद्यसिद्धा इति पूर्वत्रासिद्धम् इत्यत्र उक्तं वर्तते। तथा च त्रिपाद्यां यानि यानि कार्याणि भवन्ति तत्सर्वमपि सपादसप्ताध्यायीं प्रति असिद्धं वर्तते। अतः
अत्र ससजुषोरुः इति सूत्रेण यदृत्वम् आगतं तत्तु अतोरोरप्लुतादप्लुते इति सूत्रस्य ज्ञानमेव नास्ति तस्य। तथा च अत्र कथं तत्र ऋत्वस्य उत्वं विधीयते अनेन सूत्रेण इति चेत् तत्र वक्ति कौमुदीकारः उत्वं प्रति ऋत्वस्य असिद्धत्वं तु न भवति इति। उत्वं प्रति ऋत्वस्य असिद्धत्वं तु न भवति। किमर्थं? ऋत्वम् अर्थात् ऋत्वस्य असिद्धत्वं नास्ति उत्वं प्रति। कुतः? कस्मात् कारणात् इत्युक्ते ऋत्वम् अनूद्य उत्वविधेः सामर्थ्यात् इति। ऋत्वम् अनूद्य अर्थात् अत्र अतोरोः इति ऋत्वम् अनूद्य सूत्रे तस्य अनुवादं कृत्वा उत्वं विधीयते। तथा च अत्र यद्यपि सपादसप्ताध्याय्यां यत्र कुत्रापि ऋत्वं नास्ति, तथा च तत्र रोः इति ऋत्वस्य अनुवादं कृत्वा उत्वं विधीयते चेत् कस्य वा भवति अनेन सूत्रेण उत्वं? तर्हि इदं सूत्रं व्यर्थमेव स्यात्। व्यर्थं सत् कञ्चिदर्थं ज्ञापयति। किं ज्ञापयति? ऋत्वं प्रति ऋत्वस्य असिद्धत्वं न भवति इति। अर्थात् अत्र ऋत्वस्य अनुवादं कृत्वा उत्वं विधीयते। अतः तत्र यदि विधानं करोति चेत् तर्हि ऋत्वस्य असिद्धत्वम् इति वक्तुं न शक्यते। अतः तत्र ऋत्वस्य अस्य सूत्रस्य केवलं ऋत्वस्य अर्थात् उत्वं प्रति ऋत्वस्य असिद्धत्वं वर्तते इति नाङ्गीकरणीयम्। अतः अत्र सिद्धमेव वर्तते इति कृत्वा अनेन सूत्रेण किं भवति? उत्वं भवति इत्यभिप्रायः। तथा च शिव उ अर्च्यः इति सञ्जातः। एवञ्च अस्याम् अवस्थायाम् इदानीं शिव उ इत्यस्ति। उ इति इदानीम् उकारस्य अच्त्वं तावत् वर्तते एव। उकारस्य अच्त्वं वर्तते। एवमेव अत्र विद्यमान उकारः रेफस्य अर्थात् ऋत्वं तावत् सु इति प्रत्ययस्य आगतः। तथा च तत्र उकारस्य सुप्त्वमपि वर्तते। सुप्त्वमपि तत्र स्थानिवद्भावेन सुप्त्वम् अपि वर्तते इति मन्यताम्। तथा च किं भवति इदानीं? तथा सुप्त्वं वर्तते, एवं उकारः स्वयमेव अज् वर्तते इति कृत्वा अच्त्वमपि वर्तते। अतः इदं सूत्रम् आरभते इदानीं प्रथमयोः पूर्वसवर्णः इति। प्रथमयोः पूर्वसवर्णः इति सूत्रे प्रथमयोः इति षष्ठी द्विवचनान्तं पदं वर्तते। पूर्वसवर्णः इति प्रथमान्तं पदं वर्तते। एवं द्विपदात्मकं वर्तते इदं सूत्रम्। अत्र एकपूर्वपरयोः इति अधिकारसूत्रम् अत्र अनुवर्तते। अधिकारसूत्रं वर्तते एकपूर्वपरयोः इति। अकस्सवर्णे दीर्घः इति सूत्रात् अकः दीर्घः इति पदद्वयम् अनुवर्तते। इकोयणचि इत्यतः इति सूत्रेण अचि इति पदम् अनुवर्तते। ततश्च सूत्रार्थः एवं भवति अकः प्रथमयोः अचि परे पूर्वसवर्णदीर्घः एकादेशः स्यात् इति। एवञ्च अकः किमिति प्रथमयोः इत्यस्य व्याख्यानम् अनन्तरं तत्र एवम् अर्थः प्रथमद्वितीययोः अचि इति तस्य अभिप्रायः भवति। तत् कथमिति अनन्तरं वदामि। तथा च अकः प्रथमयोः अचि परे पूर्वसवर्णदीर्घः एकादेशः स्यात् इति। तथा च अत्र किं भवति? शिव उ अर्च्यः इत्यवस्थायाम् अत्र उकारः अत्र प्रथमा इत्युक्ते प्रथमा विभक्ति सम्बन्धी इत्यर्थः। तथा च प्रथमा विभक्ति सम्बन्धी अज्वर्णः परे भवति चेत् पूर्वसवर्णदीर्घः। पूर्ववर्णः कः वर्तते? शिव इत्यत्र वकारोत्तर अकारः वर्तते। तथा च स एव दीर्घतया आगच्छति। इदानीम् उदाहरणार्थं पश्यामश्चेत् यत्र हरिशब्दस्य प्रथमा विभक्ति द्विवचनं स्वीकरोतु। हरि औ इत्यस्ति। हरि औ इत्यवस्थायां किं भवति?
अनेन सूत्रेण किं भवति पूर्वसवर्णदीर्घः भवति कथं प्रथमद्वितीययोः अकः अग्वर्णः नाम इकारः हरि इत्यत्र विद्यमान इकारः तस्मात् परे तावत् औकारः वर्तते तथा च औकारः प्रथमाविभक्तेः अज्वर्णः विद्यते तथा च पूर्वसवर्णदीर्घः नाम अत्र औकारस्य एवं इकारस्य च ईकारः भवति चेत् तदा हरि इति रूपं भवति हरिः हरि इत्येव खलु तत्र शब्दः भवति तथा च तत्र हरि इति रूपं तद् अत्रापि इदानीं शिव उ इत्यवस्थायां शिवा अर्च्यः इति स्यात् इत्यापत्तिः अत्र एवम् आपत्तिं करोति परन्तु तत्र अनेन सूत्रेण पूर्वसवर्णदीर्घः न भवति किमर्थमित्युक्ते अग्रे किञ्चित् सूत्रम् आगच्छति वक्ष्यमाणसूत्रं वर्तते नादिचि इति अवर्णात् इचि परे न पूर्वसवर्णदीर्घः इति तत्र निषेधं करोति तथा च निषेधं करोति इति कृत्वा तत्र उत्वस्य पूर्वसवर्णदीर्घः न भवति इत्यभिप्रायः एवं सञ्जातमिति मन्यताम् तत्र इदानीं प्रथमयोः पूर्वसवर्णः इति सूत्रविषये वयं किञ्चित् जानीमः तत्र प्रथमयोः पूर्वसवर्णः इति सूत्रे तावत् प्रथमयोः अचिपरे अत्र प्रथमयो किं वर्तते प्रथमयोः इति वर्तते नन्वत्र एकैकस्य पदस्य अर्थज्ञानं नास्ति तत्र प्रथमयोः इति पदस्य अर्थज्ञानं नास्ति तदर्थम् इदानीं वदाम्यहम् अत्र प्रथमयोः इत्यस्ति प्रथमयोः इति पदं प्रयुक्तं वर्तते तेन पदेन कयोः ग्रहणं भवति इति जिज्ञासायाम् अत्र कौमुदीकारः उक्तवान् प्रथमयोः इत्यस्य प्रथमद्वितीययोः अचि इति अर्थात् प्रथमाविभक्ति द्वितीयाविभक्ति अज्वर्णः इति स्वीकृतवान् वर्तते अत्र प्रथमयोः इत्यनेन किमर्थं तत्र एवं स्वीक्रियते अर्थात् प्रथमयोः इत्यनेन सु औ इति द्वयमपि स्वीकर्तुं शक्यते खलु सु औजस् इत्यत्र सु औ इति प्रत्ययौ एव स्वीकर्तुं शक्नुमः खलु तथा च किमर्थम् अत्र प्रथमद्वितीययोः अच् इति स्वीक्रियते इति चेत् तत्र यद्यपि वासुपि इति सूत्रात् सुप् इति ग्रहणं सुप् इति पदम् अनुवर्त्यते अत्र अनुवृत्य तत्र सुव्विभक्त्योः इति व्याख्यानं क्रियते अतः एव कौमुदीकारः एवं वदति प्रथमद्वितीययोः परे पूर्वसवर्णदीर्घः एकादेशः इति अत्र भवतु नाम अत्र किमर्थं प्रथमायाः एकवचनद्विवचनयोः ग्रहणम् अर्थात् सु औ इत्यनयोः ग्रहणं कथं न भवति तावपि सुप्रत्ययेव वर्ततः अतः सुप्रत्ययेव वर्ततः इति कृत्वा तयोः अपि ग्रहणं कर्तुं शक्यते खलु इति चेत् तत्र उच्यते सु औ इत्यनयोः ग्रहणं तु न भवति इति किमर्थम् इत्युक्ते यदि प्रथमाद्वितीययोः अर्थात् अत्र सु औ इत्यनयोः एव ग्रहणं स्यात् तर्हि अस्मिन् सूत्रे अत्र किं स्यात् तत्र सु औ इत्यनयोः ग्रहणं न भवति इत्युक्तवान् अहं यदि भवतु यदि सु औ इत्यनयोः एव ग्रहणं स्यात् तदा यत्र नदी इति शब्दः वर्तते ईकारान्तस्त्रीलिङ्गः शब्दः नदी इति शब्दस्य बहुवचने प्रथमा बहुवचने तावत् किं भवति तत्र नदी जस् इति प्रत्ययः भवति तत्र यद्यपि नदी जस् इत्यवस्थायाम् अनेन सूत्रेण पूर्वसवर्णदीर्घस्य प्राप्तिः न स्यात् पूर्वसवर्णदीर्घस्य प्राप्तिः न स्यात् तत्र एवञ्च तत्र पूर्वसवर्णदीर्घः यदि न भवति कुतः इत्युक्ते इदानीं प्रथमयोः इत्यस्य व्याख्यानं किं कृतं वर्तते सु
औ इत्यनयोः प्रत्यययोः परयोः इत्येव व्याख्यानं कृतं वर्तते। तथा च अत्र यदि सु औ इत्यनयोः एव प्रत्यययोः ग्रहणं भवति तदा जस् प्रत्ययस्य ग्रहणं न भवति। तथा च तत्र पूर्वसवर्णदीर्घः न भवति नदी अस् इत्यवस्थायां। तन्निषेधार्थं किं कृतवान् तत्र दीर्घाजसि च इति सूत्रं तत्र उक्तं वर्तते। अर्थात् जस् प्रत्यये परे तत्र दीर्घात् शब्दात् जस् प्रत्यये परे न पूर्वसवर्णदीर्घः इति व्याख्यानं कृतं। तत्र तादृशनिषेधस्य आवश्यकता एव नास्ति। प्रसक्तस्यैव निषेधः भवति न तु अप्रसक्तस्य। तथा च तत्र प्रसक्तिरेव नास्ति चेत् तत्र निषेधः किमर्थं कृतं वर्तते। एवमेव तस्माच्चसो न पुंसि इति रामान् इत्यत्र तस्माच्चसो न पुंसि इत्यत्र तस्मात् इत्यस्य किं व्याख्यानं क्रियते कृतपूर्वसवर्णदीर्घात् इति व्याख्यानं क्रियते। तत्र कृतपूर्वसवर्णदीर्घात् इति किमर्थं व्याख्यानं कृतं कुतः इत्युक्ते द्वितीया विभक्तौ यदि पूर्वसवर्णदीर्घः प्राप्तः चेत् तदा कृतपूर्वसवर्णदीर्घात् शस्य नः स्यात् इति वक्तव्यं। परन्तु तत्र द्वितीया विभक्तौ अस्य प्राप्तिः एव नास्ति। किमर्थम् इत्युक्ते तत्र प्रथमयोः इत्यस्य किं कृतवन्तः तत्र सु औ इत्यनयोः प्रत्यययोः एव ग्रहणं भवति इति व्याख्यानं कृतवन्तः। अतः तत्रापि इदं सूत्रं व्यर्थं स्यात्। तथा च अनेन सूत्रेण अर्थात् दीर्घाजसि च इति निषेधसूत्रेण एवं तस्माच्चसो न पुंसि इत्यत्र कृतपूर्वसवर्णदीर्घात् इति व्याख्यानेन च अत्र प्रथमयोः इत्यस्य न केवलं सु औ इति प्रत्यययोः ग्रहणं कर्तव्यम् अपि तु प्रथमा द्वितीया विभक्त्योः अज्वरणे परे इति व्याख्यानं कर्तव्यम् इत्यभिप्रायः। ननु नन्वत्र भवतु नाम प्रथमयोः इत्यनेन प्रथमाद्वितीययोः एव ग्रहणं किन्तु प्रथमाशब्देन तत्र प्रथमा इति शब्देन प्रथमद्वितीययोः इत्यर्थः कथं भवति। प्रथमा इति शब्दः वर्तते तथा च द्वितीय इति शब्दः नास्ति। तत्र प्रथमद्वितीययोः इत्यर्थः कथं लभ्यते इति चेत् तत्र एवं व्याख्यानं कर्तव्यं। तत्र एवं समासः एवं भवति प्रथमा च प्रथमे तयोः प्रथमयोः इति भवति। प्रथमा च प्रथमे इत्यत्र अत्र प्रथमा शब्दस्य प्रथमः कश्चन प्रथमा शब्दः वर्तते। तत्र प्रसिद्धशक्त्या प्रथमा अर्थात् सु औ जस् इति विभक्तिवाचकः गृह्यते। तेषां ग्रहणं भवति। प्रथमा इत्युक्ते प्रथमा विभक्तिः इति ज्ञायते। अनन्तरम् अर्थात् तत्र प्रथमा इत्युक्ते सप्तविभक्तिषु प्रथमा कः भवति स एव प्रथमा विभक्तिः। तथा च तत्र प्रथमा इति शब्देन प्रथमा विभक्तिः स्वीक्रियते। अनन्तरं पुनः प्रथमा इति शब्दः वर्तते। तथा च इदानीं प्रथमा शब्देन प्रथमा विभक्तिः स्वीकृतः वर्तते। तथा च अवशिष्टाः कति विभक्तयः सन्ति इदानीं षड्विभक्तयः सन्ति। तत्र पुनः प्रथमा इत्युक्ते अवशिष्टेषु प्रथमः कः भवति इत्युक्ते द्वितीया विभक्तिः भवति। अतः अत्र किं क्रियते प्रथमयोः इत्यस्य प्रथमाद्वितीययोः अचि इति व्याख्यानं क्रियते इत्यभिप्रायः। अवगतं वा? अवगतं? तथा च तत्र प्रथमद्वितीययोः अचि परे पूर्वसवर्णदीर्घः एकादेशः स्यात्। किं भो? भवतु। तथा च अनेन सूत्रेण किं भवति पूर्वसवर्णदीर्घः भवति इति। तथा च शिव उ अर्च्यः इत्यवस्थायां तत्र पूर्वसवर्णदीर्घः प्राप्तः। एवं प्राप्ते सति नादिचि अवर्णाद् इचि परे न पूर्वसवर्णदीर्घः तत्र पूर्वसवर्णदीर्घः न भवति इति।
तथा च किं भवति तर्हि शिव उ इत्यवस्थायां किं भवति शिव इत्यत्र वकारोत्तर अकारात् परे उकारः वर्तते अतः आद् गुणः इति सूत्रेण गुणः भवति तथा च गुणे कृते शिवो अर्च्यः इति भवति शिवो अर्च्यः इत्यवस्थायां किं भवति तत्र येङप्पदान्तादति इति सूत्रेण पूर्वसवर्णदीर्घः भवति तत्र पूर्वसवर्णः भवति पूर्वसवर्णदीर्घः इति न पूर्वसवर्णः भवति तथा च किं भवति तत्र शिवो अर्च्यः इत्यवस्थायां शिवोर्च्यः इति रूपं सिद्ध्यति इत्यभिप्रायः तत्र इदानीम् अतोरोरप्लुतादप्लुते इति सूत्रस्य व्याख्यानं कृतं वर्तते तत्र दलकृत्यचिन्तनं करोति इदानीं प्रक्रिया समाप्ता शिवोर्च्यः इति प्रक्रिया समाप्ता परन्तु अत्र सूत्रे अतोरोरप्लुतादप्लुते इति सूत्रे किं करोति दलकृत्यचिन्तनं करोति तस्य चिन्तनं तावत् तत्र कदा द्वितीयादिने पाठं कुर्मः तस्य भवतु अद्यालं व्यासाय भवनाशाय श्रीशाय गुणराशये प्रज्ञाय शुद्धविद्याय